चन्द्रशेखराष्टकं चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष मां रत्नसानुसरासनं रजतात्रिशृङ्गनिकेतनम् शिञ्जिनीकृतपन्नये स्वरमुच्युतानलसायकं क्षिप्रदग्धपुरत्रयं त्रिदशालयैरभिवन्दितं चन्द्रशेखरमाश्रये मम किं करिष्यति वैयमः यमः पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितम् फाललोचनजातपापकदग्धमन्मथविग्रहं भस्मदिग्धकले वरं भवनाशनं भवमव्ययं चन्द्रशेखरमाश्रये मम किं करिष्यति वैयमा यमा पङ्कजासनपद्मलोचनपूजिताङ्ग्रिसरोरुहम् देवसिन्धुतरङ्गशीकरसिक्तशुभ्रजटाधरं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यक्षराजसखं बगाक्षहरं भुजङ्गविभूषणं शैलराजसुता परिष्कृतचारुदिव्यकले वरम् क्षेलनीलगलं परस्वदधारिणं मृगधारिणम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः कुण्डलीकृतकुण्डलीश्वरकुण्डलं वृषवाहनम् नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः भेषजम्भवरोगिणामखिलापदामपहारिणम् दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनं भुक्तिमुक्तिफलप्रदं सकलाघसङ्गनिबर्हणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः भक्तवक्षलमक्षतां निधिमक्षयं हरिपञ्जरं सर्वभूतपतिं परात् परमप्रमेयमनुत्तमं सोमवारुणभूताशनसोमपानिलखाकृतिम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः विश्वसृष्टिविधायिनं पुनरेव पालनतत्परं संहरन्तमपि प्रपञ्चमशेषलोकनिवासिनम् क्रीडयन्तमहर्निशं गणनाधयुदसमन्वितं चन्द्रशेखरमाश्रये मम किं करिष्यति वैयमः यमः सूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पटेन्न हि तस्य मृत्युभवं भवेत् पूर्णमायुररोगतामखिलाथसम्पदमादरम् चन्द्रशेखर एव तस्य दधाति मुक्तिवयत्नतः संसारसर्पदष्टानां जन्तूनामविवेकिनां चन्द्रशेखरपादाब्जस्मरणं परमौषधम् ॐ नमः शिवाय